जय श्री हरि विष्णु भक्तों आज हम सुनेंगे भगवान विष्णु का एक ऐसा चमत्कारी मंत्र जिसके नियमित जाप से आपकी सारी परेशानियां व कष्ट तुरंत दूर हो जाते हैं मान्यता है कि इस मंत्र के नियमित पाठ से इंसान को मृत्यु के भय से मुक्ति मिल जाती है व जाने अनजाने में किए गए सभी बुरे कर्मों से छुटकारा मिल जाता है यह पुरानी बीमारियों से भी सुरक्षा करता है इस मंत्र के जाप से व्यक्ति मोक्ष प्राप्त कर सकता है और जन्म मृत्यु के चक्र से मुक्त हो जाता है तो आइए भगवान श्री विष्णु के चरणों में प्रणाम करते हुए इस शक्तिशाली मंत्र का पाठ

भूत भूत ृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च भुक्तानां परमं गतिः अव्ययः पुरुष साक्षी क्षेत्रे गोपसरे वच योग योग विदाम् नेता प्रधानः पुरुषेश्वरः नरसिंह वपु श्रीमान् केशव पुरुषोत्तमः सर्वे सर्व शिव स्थाणु भूतादिनिधि अव्ययः

वृषा कपि अमे अत्मा सर्वयोग विनिसृतः वसु वसु मनासत्य समात्मा समितं समः अमोघ पुण्डरीकाक्षमा वृषा कृतिः रुद्रो बहु शिरा बभ्रु विश्वयोनि अमृत शाश्वतस्थाणु परारोहो महातवः

I don't

िः गुरु गुरुसत्य पराक्रमः निमिषो निमिष्य वाचस्वती उदारधि अग्रणी श्रीमा न्यायो नेता समीरणः सहस्र मूर्धा विश्वात्मा सहस्राक्ष सहस्रपाद आवर्तनो निवृत्तात्मा संवृता सम्प्रमर्दनः अहं संवर्त को विहिनी अनिलोधरणी धरः सुप्रसादः प्रसन्नात्मा विश्वदृग् सत्कर्ता नारायणो नरः असङ्ख्ये प्रमेयात्मा विशिष्टकृ शुचिः सिद्धार्थे दसिद्धिः वृषा हि वृषभू विष्णु वृषपर्वा वृषोधरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुह ज्यो दुर्धरो वग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूप शिपि विष्ट प्रकाशनः ओजतेजोधरः प्रकाशात्म प्रदापनः विद्युत्क्षोमन्त्र चन्द्रां शुभस्कर दुतिः अमृतांशुद्ध भानु शश बिन्दु सुरेश्वरः औषधं जलसेतु सत्यधर्म पराक्रमः भूतभव्यभवन्नाथ पवन पावनो कामः कामकृत्कान्ता कामः कामकृत्प्रभुः युगादिकृतयुगावर्तो नैकमायो महार्षणः अदृश्यो व्यक्तिरूपष्व सहस्राजित् इष्टो विशिष्य शिष्टेश्च इस्ट शिगण्डी नोधः क्रोधकृत्कर्ता क्रोध विश्वबाहु महीधरः अच्युता प्रथिता प्राणा प्राणदो वा सवानुजा अपामनिर्दिष्टानाम् अप्रमत्त प्रतिष्ठितः स्कन्द स्कन्धा धूर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानु आदिदेव पुरन्दरः अशोकतारणतार शूर शौरि जनेश्वरः अनुकूलशतावर्ता पद्मि पद्मनिभीषणः पद्मनाभोरविन्दाक्ष पद्मगर्भशरीर महर्दीर्ध वृद्धात्मा महाक्षो गरुडाध्वजः अतुल शरको भीम समयज्ञो हविर्हरिः सर्वलक्षण्यलक्षण्यो लक्ष्मीवान समितिं जयः विक्षरो रोहितो मार्गो हेतुदामोदासः महीधरो महाभागो वेगवानमिताशनः उद्भव शोवणो देव श्रीगर्व परमेश्वरः करणं करणं कर्ता विकर्ता कहनो गुहा व्यवसायो व्यवस्थान संस्थानस्थानो ध्रुवृद्धिष्टाष्टाण पर दर्म प्राणुः हिरण्यगर्भशत्रुघ्नो व्याप्तो वायुदोक्षरः ऋतु सुदर्शन काल परमेष्टिः परिग्रह उग्रसंवत्सरो दक्ष विश्रामो विश्वदक्षिणः विस्तारस्तावस्थाणु महाभोगो महा क्षत्र महा नेमि महा नक्षत्रे क्षमक्षामा समीहनः यज्ञ इच्छं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रता सुमुख सूक्ष्म

शरीरा भूतभृत्पोक्ता कविन्द्रो भुरि दक्षिणः सोमपोमृत पासो पुरुजिता पुरुषोत्तमः अजो महासौभाव्यो जीता मित्रप्रमोदनः आनन्दो नन्द नोनन्द सत्यधर्मात्रिविक्रमः महर्षिकपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपद श्रीदशाध्यक्षो कृतान्तराहो गोविन्द सुषीणा कनकाङ्गदी भूयो गम्भीरोगेन गुप्तश्चक्र कदा धरः वेदा स्वपूजिता कृष्णौ वरुणो वारुणो वृक्षः भगहानन्दे वनमाले हलायुधः आदित्य ज्योतिरादित्य सहिष्णु गति सप्तमः सुदन् वा खण्ड परशुर दारुणो द्रविण प्रदः दिवि सर्व दृव्यासो वाचस्पति अयो निजः त्रिसामसाम गाम निर्वाणं भीषजम् भिषक् संन्यासकृच्छ पश्यन्तो निष्ठा शान्ति परायण शुभाङ्गमुदा कुबलेशयः गोहितो गोप तिरुगुप्ता वृषभक्षो वृषप्रियः अनिवर्ती वृत्तात्मा संक्षेप शिवः शिव स वक्ष श्रीनिवासः श्रीपति श्रीमताम्बरः श्रीश्रीष श्रीनिवासः श्रीनिधि श्रीविभवनः श्रीधराशेखराश्रय श्रीमानलोकत्रयाश्रय स्वक्ष स्वतानन्दो नन्दिर् ज्योतिर्गणेश्वरः विजेतात्मा विधेयात्मा सत्कृतिश्चिर संचयः उद्दीर्ण सर्वथाक्षुर् नि शाश्वतशिरः भूषयो भूषणो भूतिर् विशोकशोकनाशनः अर्चिष्मान अर्चितकुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नो मितविक्रमः काल ने मिनी शौरी सूरज ने त्रिलोकात्म हा त्रिलोकात्मा त्रिलोकेशा केशवा केशिहा हरि ही कामदेव कामपाला काम पाला कामी पूर्व विष्णु अन्य देशवा ब्रह्मण्यो ब्रह्मकृत् ब्रह्म ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद्ब्रह्मणो ब्रह्म ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्म महातेज महोरगः महाक्रतुर् महायज्वा महायज्ञो महाहविः स्वयस्तव प्रियस्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णपुरेता पुण्य पूर्ण्यकीर्तिरणामयः मनो जवासु वसु रेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसु मनाहवी सद्गति सकृति सत्ता सद्भूति सत्परायणः शूरसेनुयदुश्रेष्ठा सन्निवासुयामुनः भूतवासो वासुदेवा सर्वासुनिलयो नलः दर्पहा दर्पतो रोधा पराजितः विश्वमूर्तिर् महामूर्तिर्दीप्तमूर्तिर् अमूर्तिमान् अनेका मूर्तिर्व्यक्ता शतमूर्ति शतानः एको नैक सभा का किं यत् तत् पद्मानुत्तमं लोकबन्धु लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाको वराङ्गचन्दनाङ्गी विरह विषमशून्यो कृताशिरा चलश्चलः अमानिमानतोमान्यो लोकस्वामि त्रिलोक त्रिक् सुमेधामेध जोधन्य सत्यमेधा धराधरः धरा तेजो विषुद्धिधरः सर्वशस्त्रभृताम्बरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गताग्रजः चतुर्मूर्तिर्चतुर्बाहुश्चतुर्व्यूहा चतुर्गतिः चतुर चतुर चतुरात्मा चतुर चतुर्भावा चतुर्वेदा विवेकपात् सामावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गो लोकसारङ्ग सुतन्तुस्तन्तुवर्धनः इन्द्रकर्म महाकर्मा कृतकर्म महा कृतागमः महा। उद्भव सुन्दरसुन्दो रत्ननाभसुलोचनः अर्को वाजस न शृङ्गि जयन्त सर्वविज्जयी सुवर्णबिन्दुरशोभ्य सर्ववागीश्वरः महाहृदौ महाकृतो महाभूतो महा महानिधा कुमुद कुन्दराकुन्द पावनो निलः अमृतांशोऽमृता अम्रिता वपुः सर्वज्ञ सर्वतोमुखः सुलभ सुभृतसिद्ध शत्रुजिशत्रुतापनः निग्रदोधुम्बरवश्वत्थ चाणुरान्ध्रनिषूदनः सहस्रार्चि सप्तजिह्वा सप्तैधा सप्तवाहनः अमूर्तिर्नगो अचिन्त्य भयकृभयनाशनः ना अणुबृहत्कृश स्थूलो गुणनिर्गुणो महान् अधृत स्वधृत स्वस्य राघवंशो वंशवर्धनः कथितो योगी योगिश सर्वकामदः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डोदमयितादमः अपराजितः सर्वसहो नियन्ता नियमो यमः सप्तवान् सत्विक् सत्य सत्यधर्मपरायणः अभिप्रायप्रियः प्रियकृत्प्रतिवर्धनः

जन नो जन जन्मादि भीमो भीम पराक्रमः आधार अनिल योधाता पुष्पहास प्रजागरः उद्वर्ग सत्पथाचार प्राणद प्रणवपणः प्रमाणम् प्राण नीलय प्राण मृत् प्राण जीवनः तत्त्वम् तत्त्व विदेकात्मा जन्म मृत्यु जरातिग

वनमालि गी शृङ्गी शङ्खि शखि जनन्दकी नारायणो विष्णु वासुदेवोभिरक्षतो